ओम शन्नो मित्रः शं वरुणः शन्नो भवत्वर्यमा शन्न इन्द्रो बृहस्पतिः शन्नो विष्णुरुक्रमः नमो ब्रह्मणे नमस्ते वायो त्वमेव प्रत्यक्षं ब्रह्मासि त्वमेव प्रत्यक्षं ब्रह्म वदिष्यामि ऋतं वदिष्यामि सत्यं वदिष्यामि तन्मामवतु तद्वक्तारमवतु अवतु माम् अवतु वक्तारम् ओम शांति शांति शांतिः। ओम नमो ब्रह्मादिभ्यो ब्रह्म विद्या संप्रदाय कर्तृभ्यो वंशर्षिभ्यो महद्भ्यो नमो गुरुभ्यः। सर्वोपप्लवरहितः प्रज्ञानघनः प्रत्यगर्तो ब्रह्मैवाहमस्मि ब्रह्मैवाहमस्मि। शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय दक्षिणामूर्तये नमः। ॐ सहनाववतु सहनौ भुनक्तु सह वीर्यं करवावहै तेजस्विनावधीतमस्तु मा विद्विषावहै। ॐ शान्ति शान्ति शान्तिः। ॐ नमो भगवते वैवस्वताय मृत्यवे ब्रह्म विद्याचार्याय नचिकेतसे च। प्रथम मंत्रतः एकवारं मंत्राणाम् उच्चारणं कुर्मः। ऋतं पिबन्तौ सुकृतस्य लोके गुहां प्रविष्टौ परमे छाया तपो ब्रह्मविदो वदन्ति पञ्चाग्नयो ये च तृणाचिकेताः यस्सेतुरिजानानाम् अक्षरं ब्रह्म यत्परम् अभयं तितीर्षतां पारम् नाचिकेतं शकेमहि आत्मानं रथिनं विद्धि शरीरं रथमेव तु बुद्धिं तु सारथिं विद्धि मनः प्रग्रहमेव च इन्द्रियाणि हयानः
इन्द्रियाणि विषयांस्तेषु गोचरान् विषयांस्तेषु गोचरान् आत्मेन्द्रियमनोयुक्तम् आत्मेन्द्रियमनोयुक्तम् भोक्तेत्याहुर्मनीषिणः भोक्तेत्याहुर्मनीषिणः। अत्र आचार्यः ब्रह्मविद्यायाः साक्षात् मृत्योः देवता यमराजः एव अस्ति, यस्य स्वस्य आत्मस्वरूपस्य ज्ञानमस्ति, स्वयं उपासनाभिः उत्तमैः कर्मभिः देवशरीरं प्राप्तवान् अस्ति, एतस्य लोकस्य यमलोकस्य स्वामी अस्ति। कथं प्राप्तवान् अस्ति? तस्य एतद् यत् साधनम् अर्थात् कार्यकरण संघातः देहेन्द्रियादि एतत् सर्वमेव साधनमस्ति, स्वयं साधितवान् अस्ति। अतः साधनस्य तस्य परिपूर्णं ज्ञानमपि अस्ति। तस्मात् सः अस्मान् बोधयितुम् अथवा नचिकेतसं बोधयितुं देहः साधनमस्ति इति स्पष्टतया निर्दिशति। देहः साधनम् इति कथनमात्रं न पर्याप्तम्। देहः केन प्रकारेण साधनं भवति? देहः भोगार्थं साधनमस्ति इति तु सुप्रसिद्धम्, परन्तु देहः एव मोक्षार्थमपि साधनमस्ति इति स्पष्टतया सूचनीयं भवति। तदर्थं देहस्य रथरूपकल्पना क्रियते। यथा रथः इत्युक्ते एकं वेहिकल् अस्ति, गन्तुं माध्यमम् अस्ति नयनाय। यथा रथः भवति, रथे केचन अश्वाः भवन्ति। ते अश्वाः मार्गं प्रति गच्छन्ति। मार्गाः बहवः सन्ति। कः मार्गः आश्रयणीयः, कुत्र गन्तव्यं, किं लक्ष्यं, गन्तव्यस्थानं किम्, अश्वाः तु नैव जानीयुः। अतः तदर्थं कश्चन तेषाम् अश्वानां नियन्त्रणाय आवश्यकः भवति। सः आवश्यकः भवति सारथिः। सारथिः अश्वः, द्वयोः मध्ये अपि नियन्त्रणाय किमपि माध्यमम् आवश्यकं भवति। अतः रज्जुः, वल्गा, रशना इति तत्र माध्यमं भवति। पुनः यदि अश्वाः नियन्त्रणे सन्ति, साधिताः सन्ति, तर्हि यः सारथिः अस्ति तस्य इच्छानुसारं गमनं कुर्युः। यदि साधिताः अश्वाः न सन्ति, नियन्त्रिताः न सन्ति, तर्हि ते अश्वाः कुत्रचित् अपि गन्तुं शक्नुवन्ति। यतः यत्र तेषां मनः दृष्टिः गन्तुं भवेत्, स्वच्छन्दतया गच्छेयुः इति। अपरं च यदि नियन्त्रणं सम्यक् नास्ति, वल्गा सम्यक् नास्ति,
सारथेः अश्वानां मध्ये नियन्त्रणस्य यत् साधनमस्ति माध्यममस्ति तदपि यदि सम्यक् नास्ति तर्हि स्वच्छन्दतया नयति, इतस्ततः कुत्रचित् ते गच्छेयुः। अतः तस्य अपि बहु महत्त्वम् अस्ति, इत्युक्ते महत्त्वपूर्णं योगदानं भवति। एवं चेत् सारथिः, वल्गा, अश्वाः सर्वेषां यदि सम्यञ्चनमस्ति, एकदृष्ट्या एकेन मनोभावेन यदि गमनमस्ति तर्हि गन्तव्यं प्राप्तुं शक्यते। गन्तव्यं कः प्राप्तुम् इच्छति? रथे उपविष्टः रथस्वामी। अतः रथस्वामी योग्यस्थानं प्राप्तुं शक्नोति। भारते बहवः वदन्ति केचन चीटर्स भवन्ति, चीटिंग कुर्वन्ति, छलं कुर्वन्ति, रेलस्थानकतः यात्रिणं स्वीकुर्वन्ति, अनन्तरं घण्टां यावत् कुत्रचित् आटयित्वा पुनः तत्रैव प्रापयन्ति अथवा कुत्रचित् अन्यत्र समीपे एव त्यजन्ति। यतः सारथिः सम्यक् नासीत्। यदि सारथिः सम्यक् नास्ति तर्हि विद्यमानः तत्र उपविष्टः यः स्वामी अस्ति सः अपि कुत्र स्थानं प्राप्नुयात्, कुत्र गच्छेत्? एवं स्वाभाविकः अनुभवः अस्ति। एवमेव अत्र देहस्य रथरूपकल्पनया यदा उच्यते तदा देहे विद्यमानः अयम् आत्मा यः देहेन्द्रियैः सह तादात्म्यं प्राप्य विद्यते, अतः सः एव आत्मा कामान् विविधान् कामयते। अतः कामान् प्राप्तुं तदर्थं प्रयतते। कामान् प्राप्तुं प्रयतते इत्युक्ते स्वर्गलोकम् इच्छति चेत् स्वर्गलोकं प्राप्तुं प्रयत्नं करोति, अथवा पुत्रपौत्रान् प्राप्तुम् इच्छति चेत् तान् प्राप्तुं प्रयतते। यदिच्छति तदर्थं सः प्रयासं करोति। अतः कामपूर्त्यर्थं सः प्रयासं करोति। प्रयासं करोति इत्युक्ते यज्ञयागादिकं करोति चेत् देहद्वारा एव मनसा बुद्ध्या एव निर्वर्त्यते तत्सर्वमपि। एवमेव जगत् असारम्, संसारः असारः इति यदा विचारयति तदा जगतः मोक्षणं प्राप्तुं सः प्रयतते। यदा मोक्षणं प्राप्तुं प्रयतते तदा सः तत् उपायं करोति। एवं तदर्थम् अपि देहेन्द्रियादिकम् एव साधनमस्ति, माध्यममस्ति। अर्थात् एतेन एव देहेन अयम् आत्मा स्वस्वरूपावबोधनाय अपि एतेनैव देहेन अयम् आत्मा स्वर्गादिलोकान् प्राप्तुम् अपि प्रयत्नं करोति। माध्यमं तस्य अयं देहः शरीरमेव इति सिद्धं भवति। एवं चेत् रथरूपकल्पनया अत्र आचार्यः किं निर्देष्टुम् इच्छति? अयम् आत्मा यस्मिन् रथे उपविष्टः अस्ति तस्मिन् रथे यथा स्वाभाविक रथे उदाहरणे दृष्टान्ते अश्वादयः भवन्ति तथैव अत्रापि केचन घटकाः सन्ति। के रथं चालयितुं रथचालकः कश्चन सारथिः। अत्र सारथिस्थानीया अस्ति बुद्धिः। एवं अश्वानां सारथेः द्वयोः मध्ये नियन्त्रणाय किंचन साधनमस्ति, वल्गा रशना। तत् अत्र वल्गा स्थानीयमस्ति मनः। रथं नेतुम् अश्वाः सन्ति। अश्वाः
द्वित्राः चत्वारः पञ्च षड् अथवा इतोपि अधिकाः अपि भवितुम् अर्हन्ति, परन्तु एतस्मिन् रथे पञ्च अश्वाः सन्ति। एवम् एतान् पञ्च अश्वान् नियन्त्रयितुं वल्गा स्थानीयं मनः। मनः इत्युक्ते वल्गा कस्य हस्ते वर्तते? बुद्धेः हस्ते अस्ति। अतः बुद्धिः सारथी। पुनः बुद्धिः सारथिः कीदृशी अस्ति? सारथी कीदृशः अस्ति? सारथिः किं मनसः नियन्त्रणे अस्ति उत मनः बुद्धेः इत्युक्ते सारथेः नियन्त्रणे अस्ति इति द्रष्टव्यम्। यदि नियन्त्रणं बुद्धेः हस्ते अस्ति, सारथेः हस्ते अस्ति, तर्हि समीचीनतया पञ्चवल्गानामपि सञ्चालनं नियन्त्रणं करोति। कस्यां दिशि गन्तव्यं तदनुसारं सः संकेतेन अश्वान् नेतुं शक्नोति। एवं नास्ति चेत्, वल्गानाम् उपरि यदि तस्य नियन्त्रणं नास्ति चेत् दक्षिणदिक् विद्यमानः अश्वः अन्यत्र गच्छति, वामदिक् विद्यमानः अश्वः अन्यत्र गच्छति, मध्ये विद्यमानाः अश्वाः न जाने कस्य अनुसरणं कुर्युः, कुत्र नयेयुः। अतः मनः बुद्धेः नियन्त्रणे भवेत् इति अनिवार्यमस्ति। योग्यं साधनं तदानीमेव वक्तुं शक्यते। एवं चेत् बुद्धिः दृढास्ति, जानाति किं करणीयमिति अनुभवोऽपि अस्ति। बुद्धिः मनसः नियन्त्रणं कृत्वा मनद्वारा मनसा अश्वानां नियन्त्रणं करोति। ते अश्वाः तदनु गन्तव्यं प्रति गच्छन्ति। अतः एतद् यदि योग्यरीत्या अस्ति तर्हि एव गन्तव्यं प्राप्तुम् अथवा प्राप्तव्यं प्राप्तुं शक्यते, अन्यथा शक्यं न भवति इति निर्देष्टुम् इतः परम् अग्रिममन्त्रस्य आरम्भः अस्ति। अग्रिममन्त्रम् एकवारं पश्यामः, उच्चारणं कुर्मः। यस्त्वविज्ञानवान् भवति यस्तु विज्ञानवान् भवति अयुक्तेन मनसा सदा अयुक्तेन मनसा सदा तस्येन्द्रियाण्यवश्यानि तस्येन्द्रियाण्यवश्यानि दुष्टाश्वा इव सारथेः दुष्टाश्वा इव सारथिः। यस्तु विज्ञानवान् भवति अयुक्तेन मनसा सदा तस्येन्द्रियाण्यवश्यानि दुष्टाश्वा इव सारथिः। यः तु अविज्ञानवान् भवति अयुक्तेन मनसा सदा तस्य इंद्रियाणि अवश्यानि दुष्टाश्वाः इव सारथेः इति पदच्छेदः। अन्वयक्रमः यः तु अविज्ञानवान् सदा अयुक्तेन मनसा भवति तस्य इंद्रियाणि
सारथेः दुष्टाश्वाः इव अवश्यानि इन्टु ब्रैकेट भवन्ति इति अन्वयक्रमः। एकैकं पदं स्वीकृत्य तस्य एकवारम् अर्थं पश्यामः। यः तु इति पक्षान्तरे अर्थात ये बहवः सन्ति तेषु यः यः अर्थात यः बुद्धिरूपः सारथिः अविज्ञानवान् अविज्ञानवान् अर्थात अविवेकी विवेकहीनः सदा सदा इत्युक्ते सर्वकाले सर्वदा अयुक्तेन मनसा अयुक्तः इत्युक्ते असमाहितः असमाहितेन मनसा इत्यर्थः। यस्य मनः समाधानयुक्तं नास्ति इत्युक्ते तस्य नियन्त्रणे नास्ति समाहितः नास्ति। वानर इव कूर्दनं करोति गच्छति नियन्त्रणं तस्मिन् नास्ति इत्यर्थः। असमाहितेन मनसा भवति भवति इत्युक्ते वर्तते तस्य तस्य इत्युक्ते बुद्धिरूपसारथेः बुद्धिरूपः यः सारथी अस्ति तस्य इन्द्रियाणि इन्द्रियाणि अर्थात् अश्वस्थानीयानि चक्षुरादि इन्द्रियाणि सारथेः अर्थात बुद्धेः बुद्धि वर्तते तस्याः इत्युक्ते रथसञ्चालकस्य दुष्टाश्वाः इव अर्थात अनियंत्रित अश्वाः इव ये अश्वाः नियंत्रणे न सन्ति इत्युक्ते अनट्रेन्ड साधिताः न सन्ति तादृशाः। अवश्यानि इत्युक्ते नवश्यम् इति अवश्यं तानि अवश्यानि इत्युक्ते नियन्त्रणं नास्ति इत्युक्ते स्वच्छन्दतया आचरन्ति अर्थात स्वच्छन्दानि इन्द्रियाणि चेत् स्वच्छन्दानि अश्वाः चेत् स्वच्छन्दाः एवं अर्थः प्राप्तव्यः। भवन्ति इत्युक्ते वर्तन्ते इति। अत्र सारथिः इति बुद्धिः इन्द्रियादीनाम् अधीनः अर्थात बुद्धिः मन अनुसारेण गच्छति। मनः इन्द्रियाणां पृष्ठतः गच्छति। इन्द्रियाणि चेत् कुत्र गच्छेयुः अश्वाः कुत्र गच्छेयुः अतः स्वच्छन्दतया गमनं चेत् इत्युक्ते सारथिः बुद्धिः इन्द्रियाणाम् अधीनः अर्थात मनसः इच्छया कथनेन बुद्धिः यदि वर्तते गच्छति तर्हि मनः इन्द्रियाणां पृष्ठतः यदि वर्तते पुनः न केवलं तावदेव मनः अपि यदि इन्द्रियाणां पृष्ठतः वर्तते तेषाम् अधीने चेत् अर्थात अश्वाः इन्द्रियाणि कथं भवेयुः इति वयं जानीमः। इत्येतदर्थमेव बोधयितुम् अयं मन्त्रः अस्ति। बहु सरलः अस्ति। एकवारं भाष्यं पश्यामः। तत्रैवं सति यस्तु बुद्ध्याख्यः सारथिः अविज्ञानवान् अनिपुणः अविवेकी
अविवेकी प्रवृत्तौ च निवृत्तौ च भवति प्रवृत्तौ च निवृत्तौ च भवति यथा इतरः यथा इतरः रथचर्यायाम् अयुक्तेन अप्रगृहीतेन असमाहितेन मनसा प्रग्रहस्थानीयेन मनसा प्रग्रहस्थानीयेन सदा युक्तः भवति तस्य कुशलस्य अबुद्धिसारथेः इन्द्रियाणि अश्वस्थानीयानि अवश्यानि अशक्यानि अनिवारणीयानि दुष्टाश्वाः अदन्ताश्वाः इव इतरसारथेः भवन्ति तत्रर्थात् तदेतस्मिन् विषये अर्थात यदा देहः साधनमस्ति अयं देहः रथवदस्ति यथा रथः साधनमस्ति तथा रथ विषये यथा तथैव एतस्मिन् देह विषये एतस्मिन् साधन विषये अपि इति तत्र एवं सति अर्थात एवं अस्ति चेत अर्थात यथा अश्वादयः मनः बुद्धिः रथस्वामिनः कृते गन्तव्यं प्रति नेतुं प्रापयितुं यदि एते योग्याः सन्ति साधिताः सन्ति विवेकिनः सन्ति तदा एव प्राप्तुं शक्यते अन्यथा न शक्यते एवं अस्ति चेत एवं सति यः तु बुद्ध्याख्यः सारथिः अर्थात बुद्ध्याख्यः आख्यः इत्युक्ते आख्या इत्युक्ते नाम द्वारस्य पिधानं करोति दरवाजा बन्द नामना बुद्धि इत्युक्ते अत्र सारथी इति यथा रथे सारथिः तथा अत्र एतस्मिन् देहरथे बुद्धिरिति उच्यते अतः बुद्ध्याख्यः आख्या इत्युक्ते येन शब्देन पदेन आख्यायते परिचायते इति आख्या इत्युक्ते कथनस्य संबोधनस्य माध्यम रूप शब्दः इत्युक्ते नाम अभिधानम् बुद्ध्याख्य अर्थात बुद्धिनामना अयं यः सारथी वर्तते सः सारथिः यदि अविज्ञानवान् इत्युक्ते अनिपुणः स्वकार्ये यदि कुशलः नास्ति निपुणः नास्ति इदानीं सारथेः कार्यं किमस्ति रथसञ्चालने यदि निपुणः नास्ति ड्राइवर यदि निपुणः नास्ति तर्हि एक्सीडेंट करिष्यति अथवा मार्ग विभ्रमं प्राप्य कुत्रचित् नेष्यति अतः निपुणः इत्युक्ते मार्गमपि जानाति सम्यक् सञ्चालनमपि जानाति यानस्य कतिचन भागानां सामान्यतया तस्य बोधः अस्ति अतः आवश्यकतायां सत्यां तदपि समीचीनं कर्तुं जानाति
अन्यथा टायर पंक्चर चेत टायर परिवर्तनमेव न जानाति, स्टेप्नी अस्ति चेत किं प्रयोजनम्? अतः एतावद्वा न्यूनाधिक्यं यत्किमपि सः जानीयात्, अतः सः निपुणः इति उच्यते तद् विषये। एवं निपुणः अस्ति चेत्, यदि अनिपुणः चेत् अविज्ञानवान् इत्युक्ते अनिपुणः, तस्य नैपुण्यं नास्ति इत्युक्ते अविवेकी इत्यर्थः। सारथिः कीदृशः अस्ति? अविवेकी, अर्थात बुद्धिः कीदृशी अस्ति? अविवेकवती बुद्धिः अस्ति, विवेकं कर्तुं सामर्थ्यं बुद्धेः नास्ति इत्यर्थः। एवं अविवेकी सारथी अर्थात अविवेकिनी बुद्धिः चेत् कस्मिन् विषये? प्रवृत्तौ च निवृत्तौ च। कुत्र अश्वाः स्थगनीयाः? पुरतः गर्तः अस्ति, न स्थगयति चेत् अश्वसहितं रथः गर्ते पतति। तत्र कथं तेन स्थगनीयं? स्थगनस्य स्थगनाय तस्य कौशल्यम् आवश्यकम्। अतः नास्ति चेत् तस्य स्थगन सामर्थ्यं नास्ति, ब्रेक सामर्थ्यं नास्ति चेत् किं भवति? अतः प्रवृत्तौ च निवृत्तौ च। निवृत्तिः इत्युक्ते कुत्र स्थगनीयम् इति, अन्यथा स्थानमागत्य गच्छति, अनन्तरम् अग्रे एव गच्छति। प्रवृत्तौ च केन मार्गेण नेतव्याः अश्वाः रथः इत्यस्मिन् विषये अपि तस्य सम्यक् विवेक बुद्धिः अस्ति चेत् सम्यक् गच्छति, नास्ति चेत् कुत्र किं भवेत्? अर्थात् प्रवृत्तौ च निवृत्तौ च सः कीदृशः वर्तते? अविवेकी वर्तते। अविवेकी वर्तते इत्युक्ते रथ संचालने तस्य नैपुण्यं नास्ति। नैपुण्यं नास्ति इत्युक्ते सः मूर्खः, अतः अविज्ञानवान् इति। एतादृशः मूर्खः अविवेकी अनिपुणः सारथिः अस्ति चेत् कुत्र स्थगनीयं, कदा केन मार्गेण गन्तव्यम् इति विवेकः नास्ति चेत्, कुत्रचित् गच्छति चेत् सः कुत्र प्रापयिष्यति? देह रूप रथ विषये यदा यमराजः वदति तदा स्वर्गस्य स्थाने नरकं प्राप्तुं शक्नोति, पुत्रस्य स्थाने दैत्यं प्राप्तुं शक्नोति, राक्षसं प्राप्तुं शक्नोति। यथा कश्चन ऋषिः इन्द्रशत्रुविवर्धस्व इति कृत्वा यज्ञं करोति स्म। इन्द्रं मारयितुं, त्वष्ट इति ऋषिः इन्द्रं मारयितुं एकः बलवान् कश्चन पुत्रः आवश्यकः, यज्ञं करोति। अनन्तरं तत्र स्वरतः अपराधात् सम्यक् स्वरोच्चारणं न कृतवान्, तस्मात् इन्द्रशत्रुः इत्युक्ते इन्द्रस्य शत्रुः यः इत्युक्ते इन्द्रः एव बलवान्, तेन यज्ञं कृतवान्, पुत्रमपि प्राप्तवान्, परन्तु बलम् इन्द्रः प्राप्तवान्, परिणामतः नष्टः। अथवा कदाचित् योग्यः पुत्रः प्राप्तव्यः, तस्य स्थाने अविधिपूर्वकं कर्म कृतं चेत् योग्यस्य स्थाने अयोग्यः पुत्रः प्राप्यते। एवमेव परिणतिः भवति, परिणामः। अतः साधनं योग्यं चेत् योग्यस्थानं प्राप्तुं शक्यते, अन्यथा पुनः संसारे एव स्थापयति, अत्र एव नयति, पुनर्जन्मनि एव स्थापयति इत्यर्थः। अतः प्रवृत्तौ निवृत्तौ च यदि अविवेकी अस्ति चेत् का गतिः भवेत्? प्रवृत्तौ निवृत्तौ च भवति यथा इतरः। यथा इतरः इत्युक्ते, इतरः इत्युक्ते यः अविवेकी अस्ति तदपेक्षया पृथक् भिन्नः। अविवेकी अपेक्षया पृथक् इत्युक्ते विवेकी। यथा कश्चन विवेकी अस्ति सः प्रवृत्तौ निवृत्तौ स्थगनं गमनं वा जानाति, कुशलः अस्ति,
यथा कुशलः कश्चन गंतव्यं प्राप्नोति तथा अयं गंतव्यं न प्राप्नोति प्रवृत्तिं निवृत्तिं च न जानाति प्रवृत्तौ निवृत्तौ सामर्थ्यं नास्ति एवं रथचर्यायाम् अयुक्तेन अयुक्तेन इत्युक्ते अप्रग्रहीतेन असमाहितेन मनसा मनः कीदृशमस्ति असमाहितं मनः अस्ति असमाहितं मनः इत्युक्ते मनसि तस्य नियन्त्रणं नास्ति मनसि नियन्त्रणं नास्ति अस्माकं वयम् अवगन्तुं शक्नुमः यदि मनः अस्माकं नियन्त्रणे नास्ति तर्हि वयं नेच्छामः अयोग्यमस्ति तथापि कर्तुं विवशाः भवामः तदर्थं वयं वृथा आकृष्टाः सन्तः गच्छामः तदेव कुर्मः बहवः जानन्ति सुगर रोगः अस्ति मधुमेहः अस्ति मिष्टान्नं न खादनीयम् इति जानाति चेदपि मिष्टान्नं खादितुं किं पश्यति जनाः न सन्ति चेत् पुत्रपौत्राः न सन्ति चेत् तूष्णीं गत्वा स्वीकृत्य मुखे स्थापयति किमर्थम् एवं स्वयं जानाति चेदपि तस्य मनसि नियन्त्रणं नास्ति अतः नियन्त्रणं नास्ति चेत् किं भवति एतत् इन्द्रियं स्वयमेव तस्य देहे रोगवर्धनं करोति अर्थात स्वस्य एव साधनं स्वम् एव पीडयति इत्यर्थः एवमेव असमाहितेन मनसा अप्रग्रहीतेन इत्युक्ते मनसि प्रग्रहः प्रग्रह इत्युक्ते प्रकर्षेण गृह्णाति इति गृहीतः इति प्रग्रहः अर्थात सम्यक्तया निग्रहः नास्ति ग्रहणं नास्ति एवं असमाहितेन मनसा मनः इत्युक्ते किं मनः इत्युक्ते प्रग्रहस्थानीयमस्ति वल्गास्थानीयमस्ति अतः प्रग्रहस्थानीयेन मनसा इत्यर्थः अर्थात यः सारथी अस्ति तस्य वल्गा मनः अस्ति मनसि इत्युक्ते वल्गायां तस्य नियन्त्रणं नास्ति मनः यदि नियन्त्रितं नास्ति तर्हि अत्र तु मनः अश्वैः सह अस्ति अतः एकैकम् अश्वम् अश्वैः सह इत्युक्ते पंचेन्द्रियैः सह मनः अस्ति अतः कदाचित् चक्षुं स्वीकृत्य मनः चक्षुषं स्वीकृत्य मनः पलायनं करोति रूपं द्रष्टुम् अथवा किमपि तादृशं द्रष्टुं यत् तस्य इष्टम् अथवा स्वादमधिकृत्य रसनेन्द्रियमधिकृत्य मनः पलायनं करोति एवं पंच विषयाः सन्ति एतान् पंच विषयान् प्राप्तुं मनः तानि तानि इन्द्रियाणि स्वीकृत्य गच्छति यद्यपि अयोग्यमस्ति तथापि तत्र गच्छति यतः बुद्धिः नियन्त्रणं कर्तुं न शक्नोति बुद्धिः अपि तस्य पृष्ठतः एव भवति एवं तात्पर्यमस्ति प्रग्रहस्थानीयेन मनसा असमाहितेन मनसा एवं भवति चेत् सदा युक्तः भवति इत्युक्ते विषयान् ग्रहीतुं लग्नः भवति एवं चेत् तस्य इत्युक्ते अकुशलस्य अबुद्धिसारथेः अर्थात विवेकहीन सारथेः एतादृशायाः अबुद्धिः असारथिः सारथिः नास्ति तादृशः अबुद्धि अर्थात विवेकवती बुद्धि नास्ति तादृशी बुद्धि एव अबुद्धि अबुद्धि इत्युक्ते कुबुद्धि दुर्बुद्धि इत्यर्थः एवं तस्य किं भवति इन्द्रियाणि इन्द्रियाणि अश्वस्थानीयानि सन्ति एतानि इन्द्रियाणि अवश्यानि भवन्ति इत्युक्ते
निवारयितुम् अशक्यानि अनिवारणीयानि भवन्ति। निग्रहं कर्तुं न शक्नोति, नियन्त्रणं नास्ति, न जाने बुद्धिः कुत्र नयति। एवं चेत् एते एतेषाम् इत्युक्ते एतादृशस्य सारथेः, एतादृशस्य मनसः, एतादृशस्य इत्युक्ते एतादृग्योः दृश्योः एतयोः द्वयोः अधीने ये अश्वाः सन्ति ते अश्वाः मनसा यदा यत्र तत्र गच्छन्ति चेत् ते कुत्र गच्छेयुः। पुनः ते तानि इन्द्रियाणि अपि, ते अश्वाः अपि कीदृशाः भविष्यन्ति? स्वच्छन्दतया व्यापारं कर्तुं भविष्यन्ति। यत्र इच्छन्ति तत्र गच्छन्ति। अतः इन्द्रियं यत्र कुत्रापि गच्छति तस्य पृष्ठतः मनः अपि गच्छति। अनन्तरं बुद्धि वदति, अरे भाई तिष्ठतु, अहमपि आगच्छामि, हे भ्रातः तिष्ठ रे, अहमपि आगच्छामि। अतः बुद्धिरपि गच्छति। अन्ततो गत्वा अन्धेनैव नीयमानाः यथान्धाः सर्वेषाम् एका एव गतिः भवति, संसारगतिः, तदेव प्राप्नुवन्ति। एवम् उक्त्वा अत्र यमराजः बहु महत्वपूर्णं हिंट ददाति। एतदेव सर्वेषां दुरवस्थायाः कारणमपि अस्ति। बहवः धनस्य पृष्ठतः, बहवः लोभकारणेन, बहवः क्रोधावशेन तेषां जीवनं नाशयन्ति। अत्र सामान्ये जगति अपि व्यवहारे अपि बहु कष्टं प्राप्नुवन्ति। तेषामपि कारणानि एतानि एव सन्ति। पुनः एतत् समीचीनं चेतेव आध्यात्मिकयात्रा अपि सम्यक्तया प्रचलति इति तात्पर्यार्थः अस्ति। अतः तेषां अश्वाः कीदृशाः सन्ति? दुष्टाः सन्ति। दुष्टाः इत्युक्ते ते यथा कथञ्चित् अपि व्यवहरन्ति, अर्थात् अदान्ताश्वाः। अदान्ताः, दान्ताः, दान्तम् अर्थात् दमनम्। अश्वानाम् उपरि दमनं नास्ति, इंद्रिय दमः नास्ति। दमः इत्युक्ते निग्रहः, नियन्त्रणं नास्ति। एवं तस्य सारथेः अश्वाः एतादृशाः भवन्ति। एतादृशाः भवन्ति चेत् किं भविष्यति इति अग्रे वदिष्यति। एतद् विपरीताः भवन्ति चेत्, अर्थात् विवेकी सारथी अस्ति चेत् किं भविष्यति इति एतत् सर्वम् अग्रिममन्त्रद्वारा सूचयति यमराजः आचार्यः। अग्रिममन्त्रं पश्यामः। यस्तु विज्ञानवान् भवति, यस्तु विज्ञानवान् भवति, युक्तेन मनसा सदा, युक्तेन मनसा सदा, तस्येन्द्रियाणि वश्यानि, तस्येन्द्रियाणि वशानि, तदश्वा इव सारथेः, यस्तु विज्ञानवान् भवति, तेन मनसा सदा, तस्येन्द्रियाणि वशानि, बहु सरलमस्ति। पूर्वं मन्त्रं दृष्टवन्तः, अतः तदनु एषः मन्त्रः तु सरलः एव अस्ति। यः तु विज्ञानवान् भवति युक्तेन मनसा सदा, तस्य इन्द्रियाणि वश्यानि सदश्वाः इव सारथेः। पदच्छेदः अपि सरलः, अन्वयक्रमः अपि तथैव अस्ति। यः तु विज्ञानवान् सदा युक्तेन मनसा भवति, तस्य इन्द्रियाणि सारथेः सदश्वाः इव वश्यानि इन्टू ब्रैकेट भवन्ति।
इति अन्वयक्रमः अपि अस्ति। शब्दार्थः अपि तथैव अस्ति, यथा पूर्वमासीत् तथैव सरलः एव। अतः जानन्ति एव, शब्दार्थान् अपि जानन्ति। तथापि यः इत्युक्ते सारथी, बुद्धिनाम्ना सारथी। अत्र अविज्ञानवान् इति आसीत्, तस्मिन् अत्र किमस्ति? विज्ञानवान् अस्ति। विज्ञानवान् इत्युक्ते विवेकी, सदा सर्वदा युक्तेन समाहितेन मनसा रशनास्थानीयेन मनसा भवति तिष्ठति। तस्य बुद्धिसारथेः इंद्रियाणि चक्षुरादीनि इंद्रियाणि सारथेः अर्थात रथ संचालकस्य सदश्वाः इव साधिताः प्रशिक्षिताः अश्वाः इव इत्यर्थः। वश्यानि नियंत्रितानि भवन्ति, तानि इंद्रियाणि इत्यर्थः भवन्ति, अर्थात भवेयुः इति। एवं तात्पर्यम् एतदस्ति। तद्विपरीतम् इत्युक्ते यस्य रथस्वामिनः अयं रथः अयं देहः, एतस्मिन् रथे विद्यमानानि सर्वाणि घटकानि, अर्थात टायर, ट्यूब अस्ति चेत् ट्यूब नास्ति चेत् ट्यूबलेस टायर, तस्य सञ्चालनाय अन्यानि यानि यन्त्राणि सन्ति तानि यन्त्राणि इत्युक्ते व्हील इत्यादिकं यथा अस्ति तथैव अन्तः उपविश्यपि सञ्चालनाय तस्य अन्यानि उपकरणानि सन्ति। एतत् सर्वमपि समीचीनम् अस्ति चेत् तत् कुत्र नयति? नेता यत्र नयति। यदि नेता अपि ज्ञानवान् अस्ति चेत् सम्यक् स्थानं प्रति नयति। तद्वत् एतस्मिन् देहे अपि एतत् सर्वं यदि सुष्ठु वर्तते इत्युक्ते सारथिः विवेकी अस्ति, मनः तस्य नियन्त्रणे अस्ति, इत्युक्ते बुद्धिः विवेकवती अस्ति, मनः बुद्धेः नियन्त्रणे अस्ति, वल्गाः रशनाः अश्वानां नियन्त्रणाय या रज्जुः अस्ति सा रज्जुः अपि सम्यक्तया मनसः नियन्त्रणे अस्ति, तदनुसारमेव निर्देशं करोति। अश्वाः अपि सम्यक् अभ्यस्ताः सन्ति, अर्थात सारथिः वल्गा द्वारा अश्वानां सम्यक् नियन्त्रणं कृतवान् अस्ति। इत्युक्ते प्रत्येकमपि निर्देशम् अश्वाः जानन्ति, ते अपि ट्रेन्ड सन्ति, प्रशिक्षिताः सन्ति। एवं चेत् यत्र गन्तव्यं तत्र गन्तुं शक्यते। एतमेव अर्थमत्र सूचयति। सरलमस्ति। भाष्यं पश्यामः। यस्तु पुनः पूर्वोक्त विपरीतः भवति विज्ञानवान् निपुणः विवेकवान् युक्तेन मनसा प्रगृहीतमनाः समाहितचित्तः तदा तस्य अस्वस्थानीयानि इंद्रियाणि प्रवर्तयितुं निवर्तयितुं वा शक्यानि वश्यानि दान्ताः सदस्वाः इव इतरसारथेः यस्तु पुनः अर्थात यह सारथी
अर्थात यस्य रथस्वामिनः यः सारथी विद्यते सः सारथिः इत्युक्ते अत्र तु इति उक्तं पक्षान्तरे पक्षान्तरे इत्युक्ते एकस्मिन् अर्थे अवधारणे इत्युक्ते पूर्वोक्तः यः अस्ति तद्विपरीतः इत्यर्थः पूर्वं यदुक्तमासीत् तदपेक्षया अयं भिन्नः इति तदर्थमुक्तं यस्तु पुनः इत्युक्ते यः पूर्वोक्त विपरीतः सारथिः पूर्वोक्त विपरीतः सारथिः इत्युक्ते कीदृशः सारथिः भवति विज्ञानवान् निपुणः विवेकवान् अर्थात विवेकी यः विवेकी अस्ति अर्थात या बुद्धिः एतस्य अस्माकं देहस्य इयं बुद्धिः अर्थात अहं कर्ता इति एतद् यद् मन्यते अहम् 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 इति तद् एतद् एतस्मिन् विषये चर्चा अस्ति न तु अत्र रथः न च कार्यानस्य ड्रैवर् सर्वं ग्रहीतव्यं तत्तु केवलं दृष्टान्तमस्ति दार्ष्टान्तम् एतदेव अस्ति अहम् एतत् यत् वदन्नस्मि सः अहम् किम् अधिकृत्य वदन्नस्मि अस्माकं देहं मनः बुद्धिम् अधिकृत्य अहंकारः इत्युक्ते बुद्धिरेव इति अतः अयं सारथि सः एषः सारथिः इत्युक्ते अयं सारथिः यदि विज्ञानवान् अर्थात एषा बुद्धिः यदि विवेकवती अस्ति विवेकं कर्तुं शक्नोति विवेक सामर्थ्यम् अस्ति इत्युक्ते मनः कथं संचालनीयं कुत्र नेतव्यं कुत्र न नेतव्यं कुत्र पातनीयं कुत्र न पातनीयम् इति सर्वं जानाति इन्द्रियाणि चक्षुः कदा उद्घाटनीयं पुरतः कीदृशं दृश्यमस्ति न द्रष्टव्यं चेत् न द्रष्टव्यं न अवश्यं मनः गच्छति एव अनन्तरं गच्छता कालेन ज्ञायते अरे रे एतेन तु कुसंस्कारः अभवत् अनन्तरं सः कुसंस्कारः पीडयति वारं वारं पीडयति अतः चक्षु विषये तथैव श्रोत्र विषये श्रोत्रं कुत्र दातव्यं किं श्रोतव्यं निंदा प्रकरणं प्रचलति श्रोतुम् आवश्यकता नास्ति स्थानं त्यक्त्वा गन्तव्यं स्तुति प्रकरणमस्ति तदपि श्रोतुम् आवश्यकं नास्ति वृथा अहंकारवर्धनं भवति एकत्र अहंकारस्य आघातः भवति अहंकारस्य उपरि आघातः भवति प्रतिघातः एकत्र अहंकारस्य उपरि पुष्पार्चनं भवति अहंकारवर्धनं भवति उभयमपि त्यक्तव्यम् एवं एतादृशी बुद्धिः यदा भवति एषा बुद्धिः विज्ञानवती भवति अर्थात अयं सारथिः विज्ञानवान् अस्ति ज्ञाता अस्ति निपुणः अस्ति विवेकवान् अस्ति विवेकः अस्ति अस्य इति विवेकवान् अस्ति अर्थात विवेकवती बुद्धिः अस्ति इति एवं एतादृशम् एतस्य सारथेः एतस्याः बुद्धेः अधीने मनः एतद् यदस्ति तद् मनः अपि कीदृशं भवति युक्तं भवति समाहितं भवति अर्थात वृथा संशयं कृत्वा इतस्ततः धावनं न करोति एवं युक्तेन मनसा अर्थात प्रगृहीतं मनः अयं सारथिः कीदृशः अस्ति मनसि तस्य नियन्त्रणमस्ति समाहितचित्तः अस्ति वृथा अत्र तत्र मनसः धावनं नास्ति मनसि पर्याप्तं समाधानमस्ति बहु दृष्टं बहु भुक्तं बहु प्राप्तं बहु कृतम् इति सर्वत्र तस्य बहुकृत बुद्धिः अस्ति अर्थात अलम बुद्धिः अस्ति पर्याप्त बुद्धिः अस्ति इत्यर्थः एवं एतादृशं यस्य मनः भवति तेन मनसा अश्वाः इंद्रियाणि एतानि यानि संचालितानि भवन्ति तानि इंद्रियाणि अपि कीदृशानि भवेयुः सदा तस्य अश्वस्थानीयानि इंद्रियाणि प्रवर्तयितुं निवर्तयितुं
शक्यानि भवन्ति इत्युक्ते एतादृशी रशना वल्गा एतादृशं मनः इन्द्रियाणि स्थगयितुं शक्नोति पर्याप्तम् अलम् मनः सारथि द्वारा मनः अश्वान् नियन्त्रयितुं शक्नोति इत्यर्थः। एवम् एते अश्वाः कीदृशाः सन्ति दान्ताः सन्ति। दान्ताः इत्युक्ते दमनयुक्ताः दमनमर्थात् इन्द्रियदमः बाह्येन्द्रियदमः तत्र शमः दमः उपरतिः तितिक्षा श्रद्धा समाधानम् इत्यादिकं सर्वं पठितं खलु। वैराग्यादि साधन चतुष्टयेषु शमादि षट्क संपत्तिः अस्ति। षट्क संपत्तिः तत्र पंच संपत्तिरत्र उल्लिखिता भवति इत्यर्थः। एतस्मिन् रथे एषा पंच संपत्तिः शमः दमः उपरतिः इत्यादिकम् एतत् सर्वं एतद् युक्तम् एषा या बुद्धिः सारथिः अस्ति सह बुद्धि एव सह सारथिः एव गन्तव्यं प्रति नेतुं समर्थः भवति इत्यर्थः इति कथनस्य तात्पर्यं भवति। अर्थात् एवं चेत् तस्य इन्द्रियाणि कीदृशानि सन्ति साधितानि सन्ति। इच्छति चेत् श्रोत्रेन्द्रियं विषयं शृणोति न चेत् त्यजति। ओह निंदा विषयः त्यजति। योग्यं चेत् पश्यति भगवतः लीलां चेत् पश्यति शृणोति अन्यथा त्यजति स्थानं त्यक्त्वा गच्छति। वृथा तत्र तस्य मनः न भवति। मनः न भवति इत्युक्ते मनसा विना इन्द्रियाणि किमपि ग्रहीतुं न शक्नुवन्ति इति अस्माकं साक्षात् अनुभवः अस्ति। नेत्रे उद्घाटिते चेदपि पुरतः विद्यमानं वस्तु न दृश्यते। श्रोत्रद्वयं सम्यक् अस्ति श्रोतुं यन्त्रस्य आवश्यकता नास्ति तथापि समीपे विद्यमानः कश्चन किमपि वदति चेदपि श्रोतुं न शक्यते। किमर्थं यतः तत्र मनः नास्ति। अतः एवं तात्पर्यं किमस्ति इन्द्रियाणि मनसः अधीनानि सन्ति इत्यर्थः। अश्वाः तस्य कंट्रोल मध्ये भवन्ति नियन्त्रणे भवन्ति। एवं यदि अस्माकं साधनम् अस्ति चेत् किं फलं प्राप्यते कः परिणामः भविष्यति। यदि साधिताः अश्वाः सन्ति मनः समाहितमस्ति बुद्धिः विवेकवती अस्ति एवं चेत् तेन गन्तव्यं प्राप्तुं शक्यते अन्यथा न शक्यते इति फलं परिणामम् अग्रिममन्त्रद्वारा यमराजः सूचयिष्यति। तद् वयम् अनन्तरं द्रक्ष्यामः। पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते। ओम शांति शांति शांति। हरि ओम श्री गुरुभ्यो नमः। हरि ओम। ధన్యవాదాలు. ధన్యవాదాలు స్వామి. प्रणाम स्वामी जी। ओम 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 स्वामीजी धन्यवाद धन्यवाद स्वामी जी। ओम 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 नारायण। भवतां सर्वेषां कृते नवरात्रि पर्वस्य नवरात्रि उत्सवस्य भूरि भूरि शुभकामनाः। भवतां जीवने मातुः कृपा सदा सर्वदा भवेत्। एषा माया मार्गं प्रशस्तं कुर्यात्। माया एव दुर्गा अस्ति। अज्ञाननिवृत्तिः भवेत् अर्थात् माता स्वस्य आवरणं प्रति स्वीकरोतु। अस्माकं बुद्धिः स्वच्छा भवेत् इति भवतां सर्वेषां कृते शुभाशिषाः सन्ति। नमस्ते स्वामीजी। धन्यवादः। नमामि।
स्वामीजी। महोदय एक लघु संशयः अस्ति दान्ताः इत्युक्ते अर्थम् अवगम्यते किन्तु तत्र पदस्य कथं प्राप्तिः पदप्राप्तिः कथं भवति इति वदामि। दमु दमु इति धातुः अस्ति। दमु दमु नियन्त्रणे नियन्त्रणं करोति। दम दमनम् अर्थात् अंकुशं करोति। दमु दमु नियन्त्रणे तस्मात् भूतकृदन्ते कर्मवाच्ये त प्रत्ययः भवति। निष्ठायां त प्रत्ययः भवति। तेन त प्रत्ययेन दान्तः इति पदस्य सिद्धिः भविष्यति। अस्तु महोदय अवगतं। दान्तः दान्तं दान्ता दमनं कृतम् इत्यर्थः। अस्तु अस्तु दान्तं दमनं कृतं दान्ता दमनीकृता दान्तः दमनीकृतः दमनीकृतः दमनीकृता दमनीकृतम् अथवा दमनं कृतम् एवं तस्य अर्थः भवति त प्रत्ययनिष्ठायाम्। अतः तत् अन्तरिन्द्रियाणां शमः इति नियन्त्रणं तत्र। अतः शमः इत्यनेन शान्तः शान्तपदस्य निर्मितिः तत् तप्रत्ययेनैव शान्तः। तथैव दमनं बाह्येन्द्रियाणां दमनम् अतः दान्तः। शान्तिः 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 इति वदामः किल। दान्तिः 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 इत्यपि वक्तुं शक्यते। त्रिधा दमनम्। तद् अन्यविषये किञ्चित् किम् इत्युक्ते वयं तु यद्यत् भोक्त्वा तस्य निवृत्तिं कुर्मः पर्याप्तम् इति अलम् इति भावः कदा आगच्छति अस्माकं संसारे ये सन्ति अस्माभिः वयं इदानीं गृहस्थाः इति वदामः किल गृहस्थानां तु अलम् इति भावः गृहस्था एव आम् गृहस्थानाम् अलम्भावः कथं कदा आगच्छति इत्युक्ते अन्तिमसमये यद् सर्वं भोक्त्वा सर्वं भुक्त्वा एव भुक्त्वा एव अलम् इति भावः आगच्छति किल अन्तिमे एव तदर्थं समयः स्वीक्रियते किल सर्वेषां ब्रह्मचर्यतः एतादृशभावः न भवति कष्टम् इदानीं भवन्तः सदृशम् इति भवति किल एकवारं एव अवगतवान्। एकवारं विचारं करोतु। कः विचारः करणीयः इत्युक्ते कतिवारं जन्म गृहीतवती भवती कतिवारं ग्रहीष्यति इत्यपि वक्तुं शक्यते वा न शक्यते। यावत् कालपर्यन्तम् आत्मनः बोधः न भवति आत्मसाक्षात्कारः न भवति तावत् कालपर्यन्तं जगत् प्राप्तिः अस्ति। इत्युक्ते यदि भवन्तः सन्ति अहमपि अस्मि वदन् अस्मि एतस्मात् पूर्वं न च मम न च भवतां कस्यापि आत्मसाक्षात्कारः न जातः इति सिद्धम्। जातश्चेत् तत्र उपस्थितिः न भवेत्। एवं चेत् एतस्मात् पूर्वं कतिवारं देहं गृहीतवन्तः वयं कतिविध देहान् गृहीतवन्तः वयं कल्पनां करोतु। सदा सर्वदा एवमेव वेदान् पठामः व्याकरणं पठामः तथापि सर्वं कुर्मः सर्वं कृत्वा सर्वं प्राप्नुमः अन्ततो गत्वा देहं त्यक्त्वा पुनः अन्यत् देहं स्वीकुर्मः। कदाचित् स्त्रीदेहः कदाचित् पुरुषदेहः। स्त्रीरूपेण यदि पुरुषं प्रति बहु निन्दां करोति चेत् अग्रिमजीवने निश्चयेन पुरुषः भवति।
एतत्तु मनसः सा स्थितिः इति कारणात्। पुनः कर्मणामपि स्थितिः भवन्ति, कर्माणि अपि नयन्ति। तदनुसारं बहुविधदेहाः प्राप्यन्ते। कदाचित् ब्राह्मणदेहः, क्षत्रियदेहः इत्युक्ते एकवारं ब्राह्मणदेहः प्राप्तः इत्युक्ते सदा सर्वदा ब्राह्मणदेहः एव भवति इति नास्ति। कर्मानुसारं पुनः अन्यत् देहं प्राप्तुं शक्नोति, पशुदेहः। एवं चेत् कति युगानि समाप्तानि, कति चतुर्युगानि समाप्तानि, कति सृष्टयः समाप्ताः। ब्रह्मणः एकदिनम् एकरात्रिः इति एका सृष्टिः, पुनः ब्रह्मणः 100 दिनानि 100 रात्र्यः इति तया दृष्ट्या ब्रह्मणः यदा देह समाप्ति अस्ति महाप्रलयः इति, अर्थात एकः ब्रह्मा 100 वारं सृष्टिम् उत्पादयति, समापयति। पुनः एवं कति ब्रह्मणः आगत्य गताः, सदा सर्वदा अस्माकम् उपस्थितिः आसीत्, अन्यथा इदानीं न स्यात्। अतः चिन्तयतु, एतस्मिन् ब्रह्माण्डे तादृशं किं स्थानमस्ति यत्र वयं न गतवन्तः इति चिन्तयतु। एतेन देहेन न, अन्य देहद्वारा एतस्मिन् ब्रह्माण्डे तादृशं किम् ऐस्क्रीम् अस्ति यत् न खादितवन्तः, किमपि नास्ति। महाभारतकालस्य ब्रह्मास्त्रमपि दृष्टवन्तः, कलियुगस्य अणु परमाणु द्वारा निर्मितानि इदानीं विस्फोटकानि अपि वयं दृष्टवन्तः, श्रुतवन्तः। यथा जापानजनाः दृष्टवन्तः, वयं श्रुतवन्तः। किमपि सिस्टम नास्ति। अतः इदानीम् अलं बुद्धिं कर्तुं पर्याप्तं चिन्तनं, यदि चिन्तयति चेत् पर्याप्तं रीजन अस्ति, कारणम् अस्ति। अतः अलं बुद्धि कथं प्राप्तव्या, उपायः अस्ति। विचारं कुर्मः, तादृशं किम् अस्ति यदस्माभिः न भुक्तं, किमपि नास्ति। एवं चिन्तयति चेत् अलं बुद्धिः भवेत्। अतः वृद्धावस्थायाः प्रतीक्षा करणीया नास्ति अलं बुद्धिं प्राप्तुं। वृद्धावस्थायां दन्ताः न भवन्ति, चर्वणं कर्तुं न शक्नोति, नेत्रे कार्यं न कुरुतः, द्रष्टुं न शक्नोति कः आगतः इति। एवं कृत्वा अपि पश्यति चेदपि न दृश्यते। कश्चन वदति अयं तव पौत्रः, ओ आगतः वा इति वदति। वागिन्द्रियमपि कार्यं कर्तुं न शक्नोति, अस्पष्टं वदति। तस्मिन् समये कुत्र अलं बुद्धि करणीया अस्ति? बुद्धि स्वयमेव अलं जाता अस्ति। अतः इदानीमेव कालः अस्ति, विवेकद्वारा अलं बुद्धि प्राप्तव्या। विषयेषु सर्वेपि विषयाः समकाले समापनीयाः चेत् एषा एव बुद्धि आवश्यकी भवति। कतिवारं जन्म प्राप्ते सर्वमपि अनुभूतम् अस्ति, पर्याप्तम्। अतः केवलम् आत्मबोधाय प्रयासः, आत्मसाक्षात्काराय प्रयासः इति। अस्तु, पुनर्मिलामः। अधिक संशयाः भवन्ति एव, एकवर्गे प्रष्टुं न शक्नोमि, अग्रे पृच्छामि अहम्। एकं संशयवर्गं स्थापयामः। वेदान्तविषये एव प्रश्नोत्तरी कालांशः कदाचित् कुर्मः कालांशः। अस्तु, मिलामः। धन्यवादः। ओम
प्रणाम स्वामी जी, शुभ दिनम। नारायण नारायण।